दशकं 32 यक्षकथै पुरासुरावर्षशतं रनेषु निरन्तरेषु त्वदनुग्रहेण विजित्य दैत्यान् जननीमपि त्वां विस्मृत्य दृप्ता नितरां बभूवुः। मयैव दैत्या बलवत्तरेण हता न चान्यैरतिशक्रमुख्याः देवा अभूवन्नतिदर्पवन्तः। त्वं देवि चान्त कुरुषे स्म हासं तच्चित्तदर्पासुरनाशनाय तेजोमयं यक्षवपुर्ददाना त्वं नातिदूरे स्वयमाविरासीः। त्वां वासवाद्या ददृशुः सुरौघाः सत्य किल शङ्क्य ततैरितं किं मायासुरीवेति ततो मगोना अग्निर्नियुक्तो भवतीमवाप्तः। पृष्टस्त्वया कोऽसि कुतोऽसि चेति स चाह सर्वैर्विदितोऽग्निरस्मि मय्येव तिष्ठत्यखिलं जगश्च शक्नोमि दक्तुं सकलं हविर्भुङ् मद्वीर्यतो दैत्यगणाजिताश्च। इति ऋता शुष्कतृणं त्वमेकं पुरो निधायात दहैतदाशु एवं ज्वलन्नग्निऋतं च दग्धुं कुर्वन् प्रयत्नं न शशाकमत्तः। स नष्टगर्वः सहसा निवृत्तः ततो नीलो वज्रभृता नियुक्तः। त्वां प्राप्तवान् अग्निवदेव पृष्टो देवी स्वमाहात्म्यवचो बभाषे। मामादरिष्वानमवेहि सर्वे व्यापारवन्तो हि मयैव जीवाः। न प्राणिनः सन्ति मया विना च गृह्णामि सर्वं चलयामि विश्वम्। इत्युक्तमाकर्ण्य तृणं तदेव प्रदर्श्य चैतच्चलयेत्यबानीः। प्रपञ्चनस्तत्सचकर्म कर्तुम् अशक्त एवास्तमदो निवृत्तः। अतातिमानी शतमन्युरन्तर्अग्निं च वायुं च हसन्नवाप। त्वां यक्षरूपां सहसातिरोभूः सोदह्यतान्तस्वलगुद्भीत्या। अतः श्रुताकाशवचोऽनुसारी ह्रीङ्कारमन्त्रं सचिराय जप्त्वा पश्यन्नु मां त्वां करुणाश्रुनेत्रां ननाम भक्त्या शिथिलाभिमानः। ज्ञानं परं त्वन्मुखतः स लब्ध्वा कृताञ्जलिर्नम्रशिरा निवृत्तः। सर्वामरेभ्यः प्रददौ ततस्ते सर्वं त्वदिच्छावशकं व्यजानन्। ततः सुरादम्ब विमुक्तिमापुः भवन्तु मर्त्याश्च विनम्रशीर्षाः। अन्योन्यसाहाय्यकराश्च सर्वे मा युद्धवार्ता भुवनत्रयेस्तु। त्वदिच्छया सूर्यशशाङ्कवग्निवायुवादयो देवि सुरास्वकानि कर्माणि कुर्वन्ति न ते स्वतन्त्राः। तस्यै नमस्तेस्तु महानुभावे। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते।